चतुर्थोऽध्यायः। ओम श्री दुर्गाय नमः। अथ चतुर्थोऽध्यायः। मध्यमचरित्रम्। ఇంద్రాదిదేవతలు దుర్గాదేవిని స్తుతించుట ధ్యానం. ఓం కాళాభ్రాభాం కటాక్షరీకులభయాదాం మౌళీబద్ధేందురేకాం శంఖచక్రం కృపాణాం త్రిశిఖమపి వైరుద్భాంతీం త్రినేత్రాం సింహస్కంధగాదీరూఢాన్ త్రిభువనమఖిలం తేజసా పురయంతిం ధ్యాయే దుర్గాం జయక్షాన్ త్రిదశ పరివృత్తాం సేవితాం సిద్ధికామైః. ఓం ఋషిరువాచ శక్రాదయా సురగణా నిహతేతి వీర్యే తస్మిన్ దురాత్మాని సురారి బలే చ దేవ్యా తాం దృష్టో ప్రణతి నమ్ర శిరోధరాం సా వాగ్భిః ప్రహర్ష పులకోద్ధమచారు దేహాః దేవ్యా యయా తమిదం జగదాత్మక శక్త్యా నిశేష దేవగణా శక్తి సమూహమూర్త్యా తామంబికామఖిల దేవ మహర్షి పూజ్యాం భక్త్యా నతాస్మ విదధాతు శుభాని సానః యస్యా ప్రభావమతులం భగవాననంతో బ్రహ్మహరచ్చనహి వక్తుమలం బలం చ सा चण्डिकाखिला जगत्परिपालनाय नासाय चासुता भयस्य मतिं करोतु. या श्रीः स्वयं सुकृतिनां भवनेष्वलक्ष्मीः पापात्मना कृतिधयां हृदयेषु बुद्धिः श्रद्धा सतां कुलजन प्रभवस्य लज्जा तां त्वां नतास्मा परिपालय देवी विश्वं किं वर्णयामा तव रूपमचिन्त्यमेतत् किञ्चातिवीर्या मसूरक्षयकारि भूरि किञ्चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देव्यासुरदेवगणाधिकेषु येषु समस्त जगतां त्रिगुणापि दोषैर्नग्नायसे हरिहरा अधिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदं सभूता मव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्या समस्त सरता समुदीरनेन तृप्तिं प्रयाति सकलेषु मखेषु देवी स्वाहा शिवै पितृगणस्य च तृप्तिहेतुरुच्छार्यसे त्वमता एव जनैः स्वदा च या मुक्तिहेतुरविचिन्त्य महाव्रतात्वमभ्यस्यते सुनीयतेन्द्रिया तत्त्वसारैः मोक्षादिभिर्मुनिभिरस्त समस्त दोषैर्विद्यासि सा भगवती परमा हि देवी शब्दाप्तिका सुविमल्लर्घ्य जुषान् निदान बुद्धितरं या पदपाठवतां च साम्नाम् देवी त्रयी भगवती भवभावनाय वाता च सर्व जगतां परमार्तिहन्त्री मेधासि देवी विशाखिल शास्त्रसार दुर्गासि दुर्गा भवसागर नौरसंगा श्रीः कैटभारी हृदयैक कृताधिपवास गौरी त्वमेवासि मौलिकृता प्रतिष्ठा ईशः सह सम्मलं परिपूर्ण चन्द्र बिम्बानुकारी कनकोत्तम कान्तिकान्तम् अत्यद्भुतं प्रहृतमातरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवी कुपितं भ्रुकुटीकरालम् उद्यच्च शङ्का सदृशच्छवियन्न सद्यः प्राणान् मुमोच महिषास्तदतीव चित्रं कैच्छव्यते हि कुपितान्तकदर्शनेन देवी प्रसीद परमा भवती भवाय सद्यो विनाशायति कोपवती कुलानि विज्ञातमेता धदुनैव यदस्तमेता नितं फलं विफलं सुविपुलं महिषासुरस्य ते सम्मता जनपदेषु धनानि तेषां न च सीदति धर्मवर्गः धन्यास एव निपुतात्मजभृत्यदार येषां सदाभ्युदयाद भवती प्रसन्ना धन्यानि देवी सकलानि सदैव कर्माणि न्यास्य
धृतः प्रतिदिनं सुकृति करोति स्वर्गं प्रयाति च ततो भवति प्रसादाल्लोकत्रयेऽपि फलदा ननु देवितेन दुर्गे स्मृता हरसि भीतिमशेष जन्तोः स्वस्थैः स्मृता मतिमतीव शुभां ददासि दारिद्र्य दुःख भयहारिणिका त्वदन्या सर्वोपकारा करणाय सदा दृचित्ता जन जगदुपैति सुखस्तदैते कुर्वन्त नामा नरकाय चिराय पापम् सङ्ग्राम मृत्युमधिगम्य दिव प्रयान्तु मत्वेति नूनामहितान् विनिहंसि देवी दृष्ट्वैव किं भवति प्रकरोति भस्मा सर्वासुरनरिषु यत्प्रहीनोषि तत्रं लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूता इत्थं मतिर्भवति तेष्वपीतेति साध्भिः वज्रप्रभानिकरविस्फुरणैस्तदैग्रैः शूलाग्रकान्ति नवहेन दृशोऽसुराणाम् यन्नागता विलयमंसु मन्दीन्दुखण्डा योग्यानन्तव विलोकयातान् तदेतत् दुर्वावृत्तवृत्तसमनं तव देवि शीलम् रूपं तथैतदभिचिन्त्यमत्युल्यमन्यैः वीर्यं च वृत्तं हृतदेव पराक्रमाणां वैरश्वपि प्रकटितैव दया त्वयैतं केनोपमा भवतु ते स्या परा